विष्णु सहस्त्र नाम। चलो स्टार्ट करते हैं। आज बहुत ही एकदम रैप तरीके से गाऊंगा। ओम वासुदेवो महाविष्णुवर्मनो वासवो वसु बालचन्द्रनिभो बालो बालभद्रो बालदिव बलिबन्धन कृतद्वा वरण्यो वेदविद्वद्गिरि वेदकर्ता वेदरूपो वेद्यो वेदपरिलुप्तता वेदांगा वेत्ता वेदसो बालाधरो बलार्धन अविकारो वरेशस्य वरुणो वरुणाधिपः वीरः च वृद्धेध्वरो वन्दितः परमेश्वर आत्म च परमात्म च प्रतीकात्म च व्यत्परः पद्मनाभ पद्मनिधि पद्महस्तो गदाधर परमा परमभूतस्य पुरुषोत्तम ईश्वर पद्मजंघा पद्मपुंडरीक पद्ममालाधरा प्रिय पद्माक्ष पद्मगर्भश्च पद्मजन्य पद्मसंस्थिता अपारः परमार्थश्च पराणा च परः प्रभु पंडितश्च पंडितस्य पवित्र पापमर्दक शुद्ध परकशरूपस्य पवित्र परिरक्षकः पिपासावर्जिता पाद्या पुरुषः परिकृतसता प्रधानं पृथ्वीपद्यं पद्मनाभं प्रियं पदं सर्वेषां सर्वग्रहः सर्वविदः सर्वदः सुरः सर्वस्य जगतोधाम सर्वदर्शि च सर्वभूत सर्वानुग्रहकृतदेव सर्वभूतहितसिद्धि सर्वपूज्यस्य सर्वाद्या सर्वदेव नमस्कृतं सर्वस्य जगतो मूल्यं सकलो निष्कालन्तन सर्वगोप्ता सर्वनिष्ठा सर्वकारणं सर्वाध्येय सर्वामित्र सर्वदेवकसुरवृत्त सर्वाध्यक्ष सुराध्यक्ष सुरासुर नमस्कृतं दुष्टानां चक्षुणां च सर्वदा घातुकः सत्यपालश्च सानभः सिद्धेश सिद्धवन्दिता सिद्धसाध्या सिद्धसिद्धि साध्यसिद्धो सिद्धसुरा शरणं जगतश्चैव श्रेयं क्षेमस्तेव च शुभकृच्छोभन सौम्यं सत्यं सत्यप्रकाशनं सत्य संकल्पस्य सत्यविदः सत्यदसता धर्म च धर्मी च कर्मी च सर्वकर्म विवर्जिता कर्म च कर्ता कर्म च क्रियाकार्य तथैव च श्रीपति निरपति सीमानं सर्वस्य प्रतिरूपिता सदेवानां पतिश्चैव वृक्षीणां पतिरण्डितः पतिहिरण्यस्य त्रिपुरान्तकारी पतिस्तथा पशूनां च पतिप्रायो वसुना पतिरेव च पतिराखण्डल्यश्चैव वरुणस्य पतिस्तथा वनस्पतीनां च पतिरन्यस्य पतिस्तथा अनलस्य पतिश्चैव यमस्य पतिरेव च कुबेरस्य पतिश्चैव नक्षत्राणां पतिस्तथा औषधीनां पतिश्चैव पुरुषाणां च पतिस्तथा गणागतिपतिस्तरस्कस्य दस्य पतिरेव च सुभद्रस्य च पतिश्चैव निप्राणां च पतिस्तथा गन्धर्वाणां पतिश्चैव असुराणां पतिरुतं पर्वतानां पतिश्चैव निम्नगाणां पतिस्तथा सुराणां च पतिश्रेष्ठं श्रेष्ठकल्पस्य कपिलस्य पतिस्तथा रतानां च पतिश्चैव विरुद्धा च पतिस्तथा मुनीनां च पतिश्चैव सूर्यस्य पतिरुत्तमः पतिचन्द्रमस्य श्रेष्ठं शुक्रस्य पतिरेव च ग्रहाणां च पतिश्चैव राक्षाणां पतिस्तथा किन्नराणां पतिश्चैव द्विजानां पतिरुत्तमः सरितां च पतिश्चैव समुद्राणां पतिस्तथा सरसां च पतिश्चैव भुगानां च पतिस्तथा वितानां पतिश्चैव कुष्माण्डानां पतिस्तथा पक्षिणां च पतिश्रेष्ठं पशूनां पतिरेव च महात्मा मङ्गल्यो मेयो मन्दरो मन्दरेश्वर मेरुमर्ता प्रमाणं च माधवो कमलवर्जितः मालाधरो महादेवो महादेवेन पूजितः महाशान्तो महाभागो मधुसूदन एव च महावीर्यो महाप्राणो मार्कण्डेयर्षिवन्दितः मायात्मा माया बुद्धयो माया तु विवर्जितः मुनिस्तु मुनिस्मैत्रो महानासो महान् महाबाहुर्महादान्तो मरेण विवर्जितः महात्वाक्त्रो महात्मा च महाकायो महोदर महापादो महाग्रीवो महामानी महामन महाकृतिर्महाकीर्ति महारूपो महासुर मधुश्च माधवश्चैव महादेवो महेश्वर मखिज्यो मखिरूपी च मारणीयो मखेश्वर महाबातो महाभागो महन्ति च मानुष मानवश्च मनुष्यैव मानवा प्रियङ्कर मृगपुजश्च मृगाणं च पतिरुत्तः पुतश्च पतिश्चैव बृहस्पते पतिशनश्चरश्रयाहो केतुपरिस्तथा लक्ष्मणो लक्ष्मणश्चैव लम्बाशोलतिलस्तथा लतिस्तथा नालंकार संयुक्तो नानाचिन्दर्चर्जितः नानारसोज्ज्वलितो नानापुष्पशोभितः रामो रामपतिश्चैव सभार्यः परमेश्वर रत्नतो रत्नहर्ता च कर्मरूपी रूपविवर्जितः महारूपो ग्रहरूपश्च सौम्यस्य रूपस्थैव च नीलमेघनिभशुद्धः कालनेमिघस्तथा धूमवर्ण पीतवर्णो नानारूपहिरण्यकः विरूपो रूपश्चैव शुक्लवर्णस्थैव च स्वर्णवर्ण महायोगी यज्ञकृतेव च स्वर्णवर्णाढ्यश्चैव स्वर्णवक्षस्थैव च स्वर्णवयवश्चैव स्वर्णस्य स्वर्णमेखला स्वर्णवर्णस्य प्रदाता च स्वर्णविस्तस्थैव च स्वर्णस्य पृश्चैव स्वर्णढस्थैव च सुपर्णी च महापर्णी स्वर्णस्य च कारणं वेदनीयस्थ्यादिति आदिराधिकार्यः शिवा कारणं महतश्चैव प्रधानस्य च कारणं बुद्धिना कारणं चैव कारणं मनसः कारणं चेतसश्चैव अहङ्कारस्य कारणं भूतानां कारणं तदस्तु कारणं तद्विभावस्य आकाशकारणं तद्वतः पृथ्व्याः कारणं परम् अण्डस्य कारणं चैव प्रकृतेः कारणं तथा देहस्य कारणं चैव चक्षुषस्य कारणं श्रोत्रस्य कारणं तत्त्वतः कारणं च त्वचस्तथा जिह्वायाः कारणं
कारणं चैव प्राणस्य कारणं हस्तयोः कारणं ततः पादयोः कारणं तथा वर्चस्व कारणं ततः पायोश्चैव तु कारणम् इन्द्रियस्य कारणं चैव कुबेरस्य च कारणं यमस्य कारणं चैव ईशानस्य च कारणम् इच्छानः कारणं चैव रक्षसः कारणं परं विज्ञातः कारणं श्रेष्ठं धर्मस्य तु कारणं जन्तूनां कारणं चैव वसूनां कारणं परम् वसूनां मनुनां कारणं चैव पशूनां कारणं परं मुनीनां कारणं श्रेष्ठं योगिनां कारणं परं सिद्धानां कारणं चैव इच्छानां कारणं परं सिद्धानां कारणं किन्नराणां च गन्धर्वाणां च कारणं नदानां कारणं चैव नदीनां कारणं परं कारणं च समुद्राणां च वृक्षाणां कारणं तथा कारणं वृथा चैव लोकानां कारणं तथा पातालकारणं चैव देवानां कारणं तथा सर्पाणां कारणं चैव श्रेयस्य कारणं तथा पशूनां कारणं चैव सर्वेषां कारणं तथा देहात्मा चेन्द्रियात्मा च आत्मबुद्धिश्चैव च मनसस्य तथैव आत्मा च आत्मात्मा चेतसः जाग्रतः सुप्तस्मात्मा महदत्ता परमस्तः प्रधानस्य परमात्मा च प्रसत्मा हि परतः पृथ्व्या परमात्मा च रसस्यात्मा तथैव च गन्धस्य परमात्मा च रूपस्यात्मा तथा शब्दात्मा च वागात्मा स्पर्शात्मा पुरुषः तथा श्रोत्रात्मा तत्त्वगतमतः जीवात्मा परमसत्ता घ्राणात्मा चैव हस्तात्मा पदात्मा परमसत्ता उपस्थस्य तथैव आत्मा पायवात्मा परमसत्ता इन्द्रियात्मा च ब्रह्मात्मा रुद्रत्मा च मनोसत्ता तस्य प्रजापतिरात्मा सत्यतम परमसत्ता ईशात्मा परमात्मा च रौद्रात्मा मोक्षविद्धि यत्नवाच्च यत्नलक्ष्मी खड्गी मुरान्तकः यत्नपिलशीलस्य यदि न जायते रतः यति रूपी च योगी च योगी ध्येयो हरिसिति समीमेध च कालश्च उष्णवर्षमित्यतिस्तथा संवर्तरो मोक्षकरो मोहप्रसन्तु संसकता मोहकर्ता दुष्टानां माण्डव्यो वडवांक संवर्तो कालहर्ता च गौतमे भृगुहंगिरा अत्रि वसिष्ठ पुलापुलस्य कुस्त एव च याज्ञवल्क्यो देवर्षिश्च व्यासस्य पराशरः सर्मर्दस्य गाङ्गेयो हृषिकेशो बृहस्पतिः केशवो क्लेशहन्ता च सुवर्णकर्णवर्जितः नारायणो महाभागो प्राणस्य पतिरेव च अपानस्य पतिश्चैव व्यानस्य पतिरेव च उदानस्य पतिश्रेष्ठं समानस्य पतिस्तथा शब्दस्य पतिश्रेष्ठं स्पर्शस्य पतिरेव च कृपाणा च पतिसाध्यं सुख खड्गपालिर्धहैर्ध चक्रपाणिकुण्डलिं च श्रीवत्सस्तथैव च प्राकृते कौस्तुभग्रीव पीताम्बरधरस्तथा सुमुखो दुर्मुखश्चैव मुखेन तु विवर्जितः अनन्तरूपस्य सुनखः सुखपोलो विभुर्जिष्णुर्भ्राजिष्णुर्धुस्ति सदा हिरण्यकशिपो नीलहर्ता हिरण्यश्च विमर्दकः निहन्ता पूतनयाश्च भास्करं विनाशनः केशिनो दलनश्च मुष्टिकस्य विमर्दकः कंसदानवभेत्ता च प्रमर्दकः अरिष्टस्य हिंता च क्रूरप्रिय एव च अक्रूरक्रूररूपस्य क्रूरप्रियवन्दितः भगवान् भानुसुतः भगवतः स्वयम् उद्भवोध्वस्य स्युद्धन्वेन विचिन्त्यता चक्रधिकृच्छकुञ्चितलश्चैव चलाचलचञ्चलविजितः अहङ्कारो पवन्तिष्ठितं च गगनं पृथ्वीं जलं वायुसुसूर्यस्तत्र सौरं च जीवहत्ता घ्राणमेव च वाक्यप्रिणादजमनं वायुपस्ततैव च शङ्करस्यैव सर्वस्य छन्दिसन्धि क्रीडनः भक्तिप्रिया भर्ता भक्तिमान भक्तिवर्धन भक्ति स्तुतो भक्तपरा कीर्तिदा कीर्तिवर्धनः कीर्तिदीप्ति क्षमाकान्तिर्भाक्ति चैव दयापरः दानन्दत्त च कर्त च देवप्रिय शुचिमानं सुखदो मोक्षं कामस्याय सहस्रपात् सहस्रशीर्ष वैद्यस्य मोक्षद्वारं तथैव च प्रजाद्वारं सहस्राक्षर सहस्रकर्ष एव च शुक्रस्य सुकिरीटी च सुग्रीवकौस्तुभस्तथा प्रद्युम्ननिरुद्धस्य च हग्रीवग्रीव सुवरः मतस्य परशुरामस्य प्रह्लादो बलिरेव च शरणस्यैव नित्यस्य बुद्धो मुक्तो शरीरभृता कर्दूषणहन्ता च रावणस्य प्रमर्दकः सीतापतिश्च विष्णुभर्तास्तस्य तथैव च कुम्भेन जिन्नहिन्नत च कुम्भकर्णप्रमर्दकः नरान्तकान्तस्यैव च देवान्तकविनाशनः दुष्टासुरहिन्त च सम्परास्थितैव च नरकस्य निहिन्त च त्रिशस्य विनाशनः यमलार्जुनभेत्ता च कथपोहितकर्तस्तः वन्दिता चैव वाद्यं च बुद्धि चैव वरप्रदा सारसारप्रियश्चावरं कालहिन्दिहिन्किन्दन्ता अगस्त्यो देवलस्य नारदप्रिय प्राणोन्नपानं वस्तव्यान् च रजसत्वं सरसः उदानस्य समानस्य भेषज च भीषितः तथा कूटस्य स्वच्छरूपस्य सर्वदेव विवर्जिता चक्षुरिन्द्रियाणिश्च वर्गिन्द्रिया विवर्जिते हस्तेन्द्रिया विनेशस्य पादाभ्य च विवर्जिता पायुपस्थ विनेशस्य महापात विवर्जितः प्रबोधेन विहीनस्य च बुद्धौ च विवर्जितः चेतसः च विगतस्य प्राणेन च विवर्जितः अपानेन विहीनस्य व्यानेन च विवर्जितः उदानेन विहीनस्य समानेन विवर्जितः आकाशेन विहीनस्य
या वायुयान परिवर्जिता अग्निना च वीनस्य उदकेन विवर्जिता पृथ्वी च वीनस्य शब्देन च विवर्जिता स्पर्शेन च वीनस्य च सर्वरूप विवर्जिता रागेन विगतस्यैव अघेन परिवर्जिता शोकेन रतिश्चैव वचसा परिवर्जिता रजो विवर्जितश्चैव विकारो षड्भिरेव च कामेन वर्जितश्चैव क्रोधेन परिवर्जिता लोभेन विहितश्चैव दम्भेन च विवर्जिता सूक्ष्मस्यैव सूक्ष्मस्य सुस्थूलास्म स्थूलस्तदा विशारतो बालधश्च सर्वस्य शोभकस्तथा प्रकृति शोभकश्चैव महत् शोभकस्तथा भूतानां शोभकश्चैव बुद्धेश्च शोभकस्तथा इंद्रियाणां शोभकस्यैव विषय शोभकस्तथा ब्रह्मण शोभकस्यैव रुद्रस्य शोभकस्तथा अगम्य चक्षुस्त्रेदेव श्रोत्रागम्यस्थैव च त्वचानगम्य कुर्मस्य जिह्वान ग्रहणस्थैव च घ्राणेन्द्रियगामस्य वाचा ग्राह्यस्थैव च अगम्यस्थैव प्राणिनभ्यां पादभाग्यस्थैव च अग्राहो मनसश्चैव बुद्ध्याग्राहचित्ता अहं बुद्ध्या च ग्राहोचितः ग्राह एव च शङ्खपाणिश्च व्यस्य गदापाणिश्चैव च शङ्खपाणि कृष्णस्य ज्ञानमूर्ति परन्तपा तपस्वी ज्ञानगम्यो हि ज्ञानी ज्ञानविदेश च ज्ञेयस्य ज्ञानहीनश्च ज्ञातदिज्ञान्तरूपका भावभव्यकारो भावभव्यो भवकारो भवनो भवनाशन गोविन्दो गोपतिर्गोपः सर्वो गोपी सुप्रदं गोपालो गोपतिरश्चैव गोमतिर्गोधरस्तथा उपेन्द्रस्य न्यसिंह सरिष्यैव जनार्दन अरण्यो बृहद्भानु बृहदीप्तिपतस्ते दामोदरी श्रीकालस्य च कालस्य कालविवर्जितः त्रिसंयोदौरं त्रिदोत्पजद्वारं विक्रमो दण्डः हस्तहोदण्डकः संभेदस्तपायोजरूपी च समगम सामवेदो हतसवस्तु सुकृति सुरतर्वर्णतः हतादेवचार्य एव च गुरुपुनि च ऋग्वेदे ऋग्वेदेषु प्रतिष्ठिता यजुर्वेद विधेयकपात् बहुस्पाच्य सुपाच्यैव तथैव च सहस्रपात् चतुष्पाद विधेयकाच्च विधिर्यमो बलि सन्न्यासश्चैव सन्न्यासो आश्रम एव च ब्रह्मचारी गृहस्थः वानप्रस्थ भिक्षुका ब्रह्मस्य ब्राह्मणं क्षत्रियो वैश्यो शूद्रं वर्णस्थैव च शीलतः शीलसम्पन्नो दोषशील परिवर्जितः मोक्षाध्यात्मिक समविष्टि सुधि स्रोत च पूजका पूज्य वाक्करणं चैव वाच्यं चैव वाचका वेत्ता व्याकरणं चैव वाक्यं चैव च वाक्यविदः वाक्यसन्ध तीर्थवासी तीर्थवार्थीर्थ तीर्थादिभूतसङ्कस्य निरुक्तं तुतिद्वैतं प्रणमस्य च प्रवीणे प्रबन्धितः प्रवीणे च लक्ष्यो गायत्री च गदाधर सालग्रामनिवासनी सालग्रामस्थैव च जलाशय योग साई छे साई कुशया महीर्वर्त कार्य कारणपि द्विधर प्रजापति शास्त्रस्य कामित विराट सम्राट पुरुषत सर्वधर सारथि बलम धनी धन प्रदो धन्यो यादवान हिते रतः अर्जुनस्य प्रियश्चैव अर्जुनो भीम एव च पराक्रमो सहस्रसार विरुद्ध सारस्वतो महाविष्णु परिजातः रसतः मृतस्य तथा क्षीरमेव च इंद्राय स्मृत्न गोप्त च गोवर्धन धरतः कंसस्य नाशनाशितो हस्तिनाशना सृष्टि विशिष्ट प्रसन्नस्य सर्वलोककान्तिना मुद्राकरस्यैव सर्वमुद्रा विवर्जितः देहि स्थितस्यैव देहस्य च नियामकः श्रोत्रश्रुतिहन्तः श्रोत्रस्य श्रवणं तथा त्वक्तिस्तस्थः स्पर्श च स्पर्शनीय तथा रूपदर्श च रक्षुस्तः नियन्तचक्षुस्तथा दर्शन चैव तुझ्यास्त्रो रजस्य नियामकः घ्राणेन्द्रियो घ्राणकृत घ्राणनियामकः वाक्स्रो वक्ता च वक्त्यो वचनं विवाद नियामकः प्रतिपाणि सदा शिल्पकृक्षो हस्तयो नियामकः पदस्यैव गन्त च गन्तव्यगमनं तथा नियन्ता पादवस्यैव पादभ्य च विसर्गकर्तृ नियन्ता च अहिपादे सुखं तथा उपस्थस्य सॉरी उपस्थस्य नियन्त्रता तदन्तकर सस्ताहु शत्रुघ्न कार्तिवीर्य दत्तात्रेयस्थैव च अलर्कस्य हितस्यैव कार्तिवीर्य निग्रन्थतः कारणेमिर्महानेमिर्मेघो मेघपतिस्था अनन्नप्रोदनरूपी च हृदयनरूपप्रवर्तका धूमकृधूमरूपस्य देवकी पुत्र उत्तम देवकी नन्दन्यो नन्द्यो रोहिण्यप्रिय एव च वसुदेवप्रियश्चैव वसुदेवासु तथा दुन्दुभिर्हासरूपस्य पुष्पाहास्तस्थैव च अट्टाहासप्रियश्चैव सर्वाध्यक्ष क्षरोजरः अच्युतस्यैव सत्यास्य प्रियवर रुक्मण्याश्च पतिश्चैव रुक्मण्या वल्लभस्था गोपिना गोविल्लभस्यैव पुण्यश्लोकस्तः विवृतः वृक्षाकपर्णियो ग्रोहमूलकस्य बुद्धेस्त्राहु कीर्तो ग्रहो गजेन्द्रमुखमेखला ग्राहो विन्दच्च ग्रामणी रक्षकस्तथा किन्नरस्य सिद्धस्य छन्दस्वच्छन्द एव च विश्वरूपो विशालाक्षो दैत्यसूदन एव च अनन्तरूपो भूतस्य देवदानं संस्थितः सुसुप्तिस्थैव सुसुप्तिस्थस्य स्थानमिस्थानन्त चैव च जगतस्यैव जगतः स्थानं जगति तथा स्वप्नस्य स्वप्नस्थानस्वप्नस्थैव च जगत्सुस्वप्नसुप्तस्यैव वीनु च चतुर्थकः विज्ञानवेद्यरूपो च जीवो जीवित तथा भुवनाधिपतिश्चैव भुवननियामकः पतालवासी पतालं सौरजरुनिवासनं परमानन्दरूपी च धर्माण च प्रवर्तकः सुरगोदुर्बलश्चैव प्राणायामप्रस्ततः प्रत्याहारो धर्मधारकस्य प्रत्याहारकस्तथा प्रभाकन्ति घृषि शुद्धि स्पष्टसन्निभ अग्रगाहो गौरसस्व सुशीर्भिष्टु वष्णकार वर्षोस्वद स्वाहारतिस्तथा भोक्ता नन्द्यदा भोक्ता बोध भवित यथा ज्ञानात्मचैव देवात्मा भूमा सर्वेषु सुरवरः नदी नन्दी च नन्दिनो भारत भरतरुत्तनाशनं
चक्र श्रीपति निवृत्ति निपाणम चक्रवर्ती निवारणम ईशस्य सर्वदानम द्वारिका संश्लिष्टता पुष्कराध्यक्ष पुष्करदीप एव च भरतो जनको जन्य सर्वकार विवर्जितः निराकारो निर्मितो निरान्तको निराश्रय इति नाम सहस्रते वृषभध्वज कीर्तितं देवस्य विष्णोरिष्यस्य सर्वपाप विनाशनं पठनं द्विजस्य विष्णुत्वा क्षत्रियोजमाप्नुयात् वैश्यो धनं सुखं शूद्रो विष्णु भक्ति समन्विता। सब्सक्राइब कर दो मेरे यारों, टाटा बाय बाय गया खत्म।